हरिः ओम् श्री शिवखडक्षरस्तोत्रम् ओंकारं बिन्दुसंयुक्तं नित्यं ध्यायन्ति योगिनः कामदं मोक्षदं चैव ओंकाराय नमो नमः। ओंकाराय नमो नमः। नमन्ति ऋषयो देवा नमन्त्यप्सरसां गणाः नरा नमन्ति देवेशं नकाराय नमो नमः। नकाराय नमो नमः। महादेवं महात्मानं महाध्यानपरायणं महापापहरं देवं मकाराय नमो नमः। मकाराय नमो नमः। शिवं शान्तं जगन्नाथं लोकानुग्रहकारकं शिवमेकपदं नित्यं शिकाराय नमो नमः। शिकाराय नमो नमः। वाहनं वृषभोऽस्य वासुकीः कण्ठभूषणं वामे शक्तिधरं देवं वाकाराय नमो नमः। वाकाराय नमो नमः। यत्र यत्र स्थितो देवः सर्वव्यापी महेश्वरः यो गुरुः सर्वदेवानां यकाराय नमो नमः। यकाराय नमो नमः। खडक्षरमिदं स्तोत्रम् यः पठेत् शिवसन्निधौ शिवलोकं वाप्नोति शिवेन सह मोदते। शिवेन सह मोदते। अथ श्री सत्यकामः श्रीरुद्रयामले महामहेश्वर संवादे शिवखडक्षर स्तोत्रम्।